अभिवादये, अहमस्मि गवीषद् द्विवेदी। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखवार्ताः। अद्य प्रभृति देशव्यापिनः हर घर तिरंगा इत्याख्यस्य अभियानस्य जायते आरम्भः। ऑगस्ट मासस्य 17 दिनाङ्कं यावत् समग्रे देशे भविष्यन्ति विभिन्नाः कार्यक्रमाः। उपराष्ट्रपतिः अद्य अण्डमान निकोबार इत्यत्र राष्ट्रियध्वजमुत्तोल्य हर घर तिरंगा इत्याख्ये अभियाने भवेत् सम्मिलितः। संयुक्त राज्य अमेरिका देशस्य उपराष्ट्रपतिः JD वेन्स् इत्यसौ विगतरात्रौ प्रधानमन्त्रिणा नरेन्द्र मोदिना सह दूरवाण्या वार्तां विहितवान्। भारत संयुक्त राज्य अमेरिकयोः रणनीतिकसहभागितां दृढतरां कर्तुम् अभवत् चर्चा। झारखंड राज्ये वृत्तिपरीक्षासु वञ्चनायां सत्यां छात्राणाम् आन्दोलनं प्रवर्तमानम्। हेमंत सोरेन प्रशासनेन सह वार्ताक्रमः पुनरपि निरर्थकः सिद्धः। ऑगस्ट मासस्य 10 दिनाङ्के विधानसभायां प्रदर्शनपरं छात्राणाम् आह्वानम्। उत्तराखंड छत्तीसगढ़ राज्ययोः अतिवृष्टिकारणेन अद्य नारङ्गवर्णीया सञ्चेतना। नदीनां जलस्तरवर्धनेन ओडिशा राज्ये पुनरपि जलौघसङ्कटं दृश्यमानम्। होर्मुज़ स्ट्रेट् इत्येतं सामुद्रिकपोतमार्गम् आश्रित्य ईरान संयुक्त राज्य अमेरिका देशयोः मध्ये गतिरोधः प्रवर्तमानः। ईरान देशेन कथितं यत् यावत् स्वव्यवहारे परिष्कारं न कुरुते संयुक्त राज्य अमेरिका देशः तावत् न अनावृतं भविष्यति होर्मुज़ स्ट्रेट् इत्येतत्। कोरिया ओपन बैडमिंटन टूर्नामेंट इत्याख्यां प्रतियोगितायाम् अन्तिमचक्रं प्राप्नोत् भारतस्य अश्मिता चालिहा इत्यसौ। अद्य चीन देशस्य क्रीडिकया क्यू हान इत्यनया सह भवेत् तदीया स्पर्धा। अद्य प्रभृति देशे हर घर तिरंगा इति अभियानम् आरभते। विगतेषु 4 वर्षेषु अनेन अभियानेन प्रतिगृहं त्रिवर्णपताका प्रसारमाध्यमेन भारतीय त्रिवर्णध्वजं प्रति जनानां भावनात्मकसम्बन्धः पूर्वापेक्षया अधिकः सुदृढः विहितः। नागरिकाणां हृदयेषु राष्ट्रं प्रति प्रेम, एकतां, राष्ट्रियगौरवस्य च भावनां भावयितुम् ऑगस्ट मासस्य 17 दिनाङ्कं यावत् समस्ते देशे विभिन्नाः कार्यक्रमाः आयोजयिष्यन्ते। तावत् संस्कृतिमन्त्रालयेन नागरिकाः स्वगृहेषु सगर्वं त्रिवर्णध्वजस्य उत्तोलनाय अथ एतस्मिन् अभियाने प्रतिभागितां विधातुम् अभ्यर्थिताः सन्ति। एतदभियानं वन्दे मातरम् इत्येतस्य सार्धैकशततमाब्दस्य पूरणेन अपि संयुक्तमस्ति इति। तत्रैव उपराष्ट्रपतिः CP राधाकृष्णन् वर्यः अण्डमान निकोबार द्वीपसमूहस्य 2-दिवसीय यात्रायामस्ति। असौ तत्र अद्य हर घर तिरंगा इति अभियानस्य वन्दे मातरम् इत्येतस्य च सार्धैकशततमाब्दस्य पूरणेन सम्बद्धेषु विभिन्नकार्यक्रमेषु प्रतिभागितां कुर्यात्। अद्य प्रातः असौ श्रीविजयपुरम् इत्येतस्य ध्वजकेन्द्रे प्रतिगृहं त्रिवर्णध्वजम् इत्यभियानस्य अन्तर्गतं राष्ट्रियध्वजमुत्तोलयेत्। ततः च राज्यस्तरीये तिरंगा कॉन्सर्ट ऑन वंदे मातरम इति कार्यक्रमे प्रतिभागितामपि कुर्यात्। संयुक्त राज्य अमेरिका देशस्य उपराष्ट्रपतिः JD वेन्स् इत्यसौ शनिवासरे प्रधानमन्त्रिणा नरेन्द्र मोदिना सह दूरभाषमाध्यमेन संवादं साधितवान्। संवादावधौ उभाभ्यां नेतृभ्याम् उभयोः देशयोः व्यापकवैश्विकरणनीतिकप्रतिभागितां सुदृढतरां विधातुम् उपायेषु चर्चा विहिता। प्रधानमन्त्री मोदी सामाजिके सञ्जालपटले X इत्यत्र एतत् सूचितवान्। तत्र असौ लिखितवान् यत् संयुक्त राज्य अमेरिका देशस्य उपराष्ट्रपतेः JD वेन्स् इत्यस्य दूरभाषः समागतः। आवाभ्यां महत्त्वपूर्णक्षेत्रेषु भारत संयुक्त राज्य अमेरिका इत्यनयोः रणनीतिकप्रतिभागितां सुदृढतरां विधातुम् उपायेषु चर्चा विहिता। अहं तस्य पुत्रस्य जन्मनि तस्मै अथ सेकेण्ड् लेडी इत्येतस्यै च हार्दिकम् अभिनन्दनं प्रकाशितवान्। समस्तपरिवाराय च शुभकामनाः प्रदत्तवान्। प्रधानमंत्री नरेन्द्र मोदी दिल्ली स्थितस्य IIT संस्थानस्य 57तमे दीक्षान्तसमारोहे ह्यः मुख्यातिथिरूपेण सम्मिलितः अभवत्। शैक्षणिकक्रमे उत्कृष्टप्रदर्शनं कुर्वद्भ्यः मेधाविछात्रेभ्यः असौ पुरस्कृतवान्। सहैव IIT दिल्ली
इत्यस्य सोनीपत परिसरे स्थापितां परमप्रज्ञा इत्याख्यां सुपर कम्प्यूटिंग सुविधां राष्ट्राय समर्पितवान्। कृत्रिमबुद्धिमत्ताधृता एषा अत्याधुनिकी सुविधा डेटा साइंस, एडवांस कम्प्यूटिंग, इंटरडिसिप्लिनरी रिसर्च इत्येतेषु क्षेत्रेषु संस्थानस्य क्षमताः वर्धयेत्। प्रधानमंत्री एतस्मिन् कार्यक्रमे उक्तवान् यत् तीव्रगत्या परिवर्तमाने विश्वे प्रत्येकं क्षणः नूतनैः समाह्वानैः अवसरैः च पूर्णः अस्ति। एतस्यां स्थित्यां छात्राः समाधानेषु अधिकम् अवधानं कुर्युः। प्रधानमन्त्रीवर्यः तत्रैव उक्तवान् देशस्य युवसु विशिष्टं दायित्वमस्ति। ते देशम् आत्मनिर्भरं विकसितं कर्तुं धनात्मिकां सक्रियां च भूमिकां निभालयेयुः इति। आज कहीं न कहीं देश का कोई युवा इंजीनियर गर्व से कह रहा है, फर्स्ट इन माय ब्लड लाइन टू बिल्ड अ रॉकेट। सेमीकंडक्टर सेक्टर का उदाहरण भी हमारे सामने है। जब हमने इस दिशा में कदम बढ़ाया तो कुछ लोगों ने सवाल उठाए, कहा गया भारत ये नहीं कर पाएगा। लेकिन आज पहली सेमीकंडक्टर यूनिट्स में प्रोडक्शन शुरू हो चुका है और मैं साफ मानता हूं चिप से लेकर के शिप तक सब कुछ यहीं पर आप ही के हाथों से बनेगा। मुंबई महानगरे केंद्रीय गृहमंत्री अमित शाहः NUCFDC अर्थात नेशनल अर्बन कोऑपरेटिव फाइनेंस एंड डेवलपमेंट कॉर्पोरेशन लिमिटेड इत्यस्य नूतनस्य कार्यालयपरिसरस्य उद्घाटनं कृतवान्। एतस्मिन् अवसरे सहकारी बैंकिंग क्षेत्रीयान् नेतॄन् असौ सम्बोधितवान्। असौ कथितवान् अर्बन कोऑपरेटिव बैंक इत्येतत् संस्थानं बैंक सम्बद्धानां सेवानाम् आधुनिकीकरणे विश्वसनीयतायां च महत्त्वपूर्णां भूमिकां निभालयिष्यति इति। पवित्रे श्रावणमासे उत्तरप्रदेशस्य पश्चिमवर्ति क्षेत्रं सर्वथा शिवमयमस्ति। हरिद्वारतः गंगाजलं स्वीकृत्य लक्षशः शिवभक्ताः मेरठ मार्गेण स्वगन्तव्यस्थलानि प्रति अग्रेसराः सन्ति। एतन्मध्ये उत्तरप्रदेशस्य मुख्यमंत्री योगी आदित्यनाथः मेरठं सम्प्राप्य कांवडमार्गाणां वायवीयं सर्वेक्षणं कृतवान्। ततः च असौ मञ्चं प्राप्य शिवभक्तेषु पुष्पवृष्टिमपि कृतवान्। अभिवादनेन उत्साहान्विताः यात्रिणः अपि तदा तदा शिवोद्घोषान् कृतवन्तः। मुख्यमंत्री योगीवर्यः एतदवसरे उक्तवान् यत् कांवडयात्रिणां सुरक्षा अथ तेषां स्वागतार्थं प्रशासनं सर्वथा सज्जमस्ति इति। झारखंड राज्ये नियुक्तिपरीक्षासु कथितभ्रष्टाचारिता सन्दर्भे प्रवर्तमान विरोध प्रदर्शनकाले छात्रनेता रवीन्द्र पासवानः राज्यप्रशासनम् आन्दोलनस्य भग्नतायै प्रयासेभ्यः आक्षिप्तवान् अथ सञ्चेतनं कृतवान् यदि तेषाम् अभियाचनं न पूर्यते चेत् ऑगस्ट मासस्य 10 दिनाङ्के विधानसभा समावरणस्य बृहद आयोजनं करिष्यते। असौ उक्तवान् यत् प्रदर्शनकारी छात्राः विगतेभ्यः 15 दिवसेभ्यः अनिश्चितकालीनाय आन्दोलनाय उपविष्टाः सन्ति इति। राष्ट्रीय राजधान्यां दिल्लीनगर्याम् ऑगस्ट मासस्य वृष्टिमितिः मासारम्भस्य 8मे एव दिवसे ऊर्ध्वं गतम्। सफदरजंग क्षेत्रे अधुना यावत् वृष्टिमितिः 63.2 मिलीमीटर परिमाणात् अधिका अंकिता। तत्रैव ऋतुविज्ञानविभागस्य अनुसारम् 1929-तमाब्दात् 20-2000 यावत् ऋतुविज्ञानसम्बद्धावधेः आधारेण दिल्लीनगर्याम् ऑगस्ट मासस्य वृष्टिमितिः 66.2 मिलीमीटर परिमाणात् अधिका आसीत्। राजधान्यां शनिवासरः विगत 2 वर्षयोः ऑगस्ट मासस्य अधिकतमवर्षाणां दिवसत्वेन अपि अंकितः। हॉर्मुज़ स्ट्रेट इत्येतं सामुद्रिकपोतमार्गम् आश्रित्य ईरान संयुक्तराज्य अमेरिकादेशयोः मध्ये गतिरोधः प्रवर्तमानः अस्ति। ईरान देशेन एतस्मिन् सन्दर्भे कथितं यत् यावत् संयुक्तराज्य अमेरिकादेशः स्वव्यवहारे परिष्कारं न कुरुते तावत् हॉर्मुज़ स्ट्रेट इति न अनावृतं भविष्यति इति।
उत्तराखण्ड छत्तीसगढ़ राज्ययोः अतिवृष्टिकारणेन अद्य नारङ्गवर्णीय सञ्चेतना ऋतुविज्ञानविभागेन प्रकाशिता। नदीनां जलस्तरवर्धनेन तत्र ओडिशाराज्ये पुनरपि जलौघसङ्कटमपि अवलोक्यमानमस्ति। बैडमिण्टन् इत्यस्य भारतीया युवक्रीडिका अश्मिता चालिहा इत्यसौ सम्प्रति कोरिया ओपन बैडमिण्टन् टूर्नामेण्ट् इत्याख्यायाः प्रतियोगितायाः अन्तिमचक्रे स्पर्धेत। निर्णायकस्पर्धायाम् एतस्याम् अश्मितायाः साम्मुख्यं चीनदेशस्य क्रीडिकया हान् कियांशी इत्यनया सह भवेत्। अश्मिता इत्यसौ उपान्त्यचक्रीयायां स्पर्धायां स्वदेशस्य एव क्रीडिकां रक्षिता रामराज इत्येतां पराजित्य अन्तिमचक्रे स्थानं समार्जयत्। एतस्यां प्रतियोगितायाम् अश्मितायाः प्रदर्शनं विशिष्टमस्ति। सम्प्रति अन्तिमचक्रे समेषां दृष्टिः अस्ति यत्र अश्मिता चालिहा इत्यसौ विजयार्थं क्रीडाङ्गणे अवतरेत् इति। एतत् हि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। तावन्मङ्गलं भूयात्।